अथ षष्ठोऽध्याय धूम्रलोचनवधः ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतो वृषपूरिता समाचष्ट समागम्य दैत्यराजाय विस्तराल् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुररात् तदा सक्रोधः प्राह दैत्याना अधिपम् धूम्रलोचनम् हे धूम्रलोचनाशुत्वम् स्वसैन्यपरिवारिता तामादयबला दुष्टाम् केशाकर्षणविह्वलाम् तल्परित्राणदः कश्चिल् यदि वोत्तिष्ठते परा स हन्तव्योमरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रम् स दैत्यो धूम्रलोचन वृतषष्ट्या सहस्राणाम् असुराणाम् द्रुतम् ययौ स दृष्ट्वा ताम् ततो देवीम् तुहिनाचलसंस्थिताम् जगादोच्चै प्रयाहीति मूलम् शुम्भविशुम्भयोः न चेल्प्रीत्याद्य भवति मल्भर्तारमुपैष्यति ततो बलान्वयाम्यद्य केशाकर्षणविह्वलाम् श्रीदेव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृदा बलान्वयसि मामेवम् तदा किम् ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचन हुङ्गारेणैव तम् भस्म सा चकाराम्बिका तदा अथ क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिका क्ववृषसाय कीर्तीक्ष्णैस्तथा शक्तिपरश्वथैः ततोऽथुदसटः कोपाल् कृत्वा नादम् सुभैरवम् पपातासुरसेनायाम् सिंहो देव्या स्ववाहन कांश्चिल्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघानसमहासुरान् केषाञ्जिल्पाडयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसा कृतास्तेन तथा परे पपौ च रुधिरम् कोष्ठादन्येषाम् धुतकेसरा क्षणेन तद्बलम् सर्वम् क्षयम् नीतम् महात्मना तेन केसरिणा देव्या वाहनेनादिगोपिना श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचनम् बलञ्जक्षयितम् कृत्स्नम् देवी केसरिणा तदा चुकोपदैत्याधिपति शुम्भः प्रस्फुरिताधरा आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयताम् लिखु केशेष्वागृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिगाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये धूम्रलोचनवधो नाम षष्ठोऽध्याय ॐ श्रीमहादेव्यै नमः।